नमः संस्कृतानुरागिभ्यः सकलेभ्यः दर्शकेभ्यः। वार्तावल्याः साक्षात्काराङ्कनक्रमे अद्य कश्चन विशिष्टः विद्वान् अस्मत्समक्षं समुपस्थितः, यः पूर्वं तु आचार्यः आसीत्, नाम जगद्गुरु रामानन्दाचार्य राजस्थानसंस्कृतविश्वविद्यालये, परन्तु सम्प्रति त्यक्तवृत्तिकः साम्प्रतं। परन्तु भवान् तु गुरुकुले अपि अध्यापयति महोदय आचार्य, तत्र भवते नमः अस्तु प्रारम्भे तु। नमस्कारः। यथा मया उक्तं यत् भवान् तु तत्र आचार्यत्वं तत्र भजते स्म, परन्तु इदानीं त्यक्तवृत्तिकः ततः एतस्य मूले कः भावः भवत् मनसि आगतः? तत्र कारणद्वयम्, एकं भावनात्मकम्, एकं विवेकात्मकं। कारणद्वयं वर्तते। यदा कोरोना कालः आसीत् तस्मिन् समये अहमपि कोरोना आक्रान्तः शय्यायामेव अवर्तिषि। मम परमं मित्रं वेङ्कटरमणमहोदयः कर्णाटकसंस्कृतविश्वविद्यालये सः आचार्यः आसीत्। तस्य अनया महामार्या प्राणाः एव गृहीताः। सः भगवद्धाम गतवान्। तस्मिन् समये तत्र शय्यायाम् एव विद्यमानः अहम् अचिन्तयं, सः अत्यन्तमेव शास्त्रेषु निपुणः, सर्वेषु मैत्र्या भावनया युक्तः, तस्यापि ईदृशी दुर्दशा चेत् किमनया वृत्त्या, किमनया प्रतिष्ठया, किमनेन धनेन इति तत्र भावनात्मकः कश्चन वेगः माम् अस्मिन् त्यागे प्रेरिरत्। केवलं तदेव न, अनन्तरं विवेकः अपि कश्चित् एवं जागृतः। तत्र यावत् धनम् अस्माभिः सर्वकारात् स्वीक्रियते तस्य धनस्य समुचिता सेवा अस्माभिः अवश्यमेव न क्रियते। इदानीं विश्वविद्यालये अस्माकं का प्रवृत्तिः भवति इति वयम् अवश्यमेव जानीमः। ये तावत् विश्वविद्यालयेषु कर्म कुर्मः, अस्माकं हृदयं यदि वयं स्पृष्ट्वा चिन्तयामश्चेत् तत्र अस्माभिः किं क्रियते इति ज्ञायते। वस्तुतः ये छात्राः सन्ति, बहुशः अत्र अस्मिन् देशे नेपालदेशे छात्राः अवसरम् अलभमानाः इतस्ततः भ्राम्यन्तः कालं क्षिपन्ति। तेषां छात्राणां यदि कश्चन उपयोगः शास्त्रज्ञानार्थं, सभ्यताज्ञानाय यदि मया कश्चित् सहयोगः कर्तुं शक्यते चेत् तदेव वस्तुतः मम ज्ञानस्य वा मम जीवनस्य वा मया यत्किञ्चित् अल्पं गुरूणां कृपया ज्ञानं लब्धं तस्य उपयोगः अत्र भवेत् चेत् जीवनं सार्थकं भविष्यति अवश्यं। यावत् शक्यते तावत् बालेषु, छात्रेषु, युवसु अयं प्रचारः अस्माकं धर्मे, अस्माकं संस्कृतौ, अस्माकम् आचार्येषु एतेषां महिम्नः ज्ञानं स्यात् इति मत्वा अहं तत्र एवं कर्तुं न शक्यते। तत्र यत् निर्दिष्टं तदेव करणीयम्। अत्र यथा अस्माभिः इष्यते तथा अस्माभिः डयितुं शक्यते इति मत्वा अहम् अत्र आगतः। प्रायशः उच्यते यदा विविधविद्याविज्ञत्वं भवति तदानीं प्रश्नः भवति यत् विद्यावतां भागवते परीक्षा इति। यतोहि भवान् तु प्रवचनादिकर्मसु अपि प्रवृत्तः, अतः अहं प्रष्टुकामः यत् साधारणाः अपि जनाः अवगच्छेयुः यत् कथं विद्यावतां भागवते परीक्षा जायते इति। किमत्र एवं भगवान् तावत् मृत्तिकां भक्षितवान्। भगवान् सत्यं परं धीमहि इति स्तुतः आरम्भे एव। सः भगवान् मृद्भक्षणावसरे मातरं किं वदति? नाहं भक्षितमावान् अम्ब सर्वे मिथ्याभिशंसिनः इति, अहं मृदं न भक्षितवान् इति तत्र वदति। इदानीम् अत्र सङ्गमनं वक्तव्यं, विद्वद्भिरेव वक्तव्यं। भगवान् सत्यं वदति वा मिथ्या वदति वा इति। वस्तुतः तेन मृत् भक्षिता एव, परन्तु सः किं वदति? नाहं भक्षितवान् अम्ब इति वदति। इदानीं तस्य सत्यभाषित्वं वा मिथ्याभाषित्वं वा इति निरूपणीयं। तत्र अनेकधा निरूपणं सम्भवति। व्याकरणशास्त्रदृशा इदानीं वदामि। तत्र भगवान् किं वदति? अहं न मनुष्यावतारे अस्मि, अतः न अहं भक्षितवान् अम्ब इति एवमेव चाटुरीत्या कस्यचित् शास्त्रस्य अवलम्बं स्वीकृत्य तत्र बहूनि समाधानानि भवन्त्येव। मूलत्वं वाल्मीकीयरामायणे संतिष्ठेत, तदर्थं वस्तुतः किमपि तथाविधं तत्त्वं यत् सर्वेषु रामायणेषु आप्तं स्यात्, प्रवृत्तं स्यात्, प्राप्तं स्यात्,
तथाविधं किमपि विशिष्टं तथ्यं भवान् निरूपयितुमर्हति यत् वस्तुतः एष भावः न कथानिरूपणपरः न वस्तुतः सांस्कृतिकतथ्यादीनां यदि आविष्करणं कुर्मः तथा अथवा शास्त्रादिसन्दर्भं यदि स्वीकुर्मः तथा मूलत्वं तस्य विशेषतः संरक्षितं दृष्टिगतं स्यात्। एवमेव भगवतः त्यागाख्यः गुणः अनितरसाधारणः। तथा त्यागं कोऽपि न कृतवान्। भगवान् रामं किं वदति, अप्यहं जीवितं जह्यां त्वां वा सीते सलक्ष्मणां न तु प्रतिज्ञां संश्रुत्य ब्राह्मणेभ्यो विशेषतः इति। तो भगवतः स्वकीयजीवनस्य त्यागे एव तत्रापि सन्नद्धः वर्तते, सीतात्यागे अपि सन्नद्धः वर्तते, परन्तु प्रजापालनकर्मणि साधुरक्षणकर्मणि सः अत्यन्तं दृढव्रतः वर्तते। भगवान् त्यागं करोति, वैराग्यं तस्य वर्तते अतः त्यागं करोति इति न। भगवान् वाल्मीकिः किं वदति, ऐश्वर्यस्य रसज्ञः सन् कामानाञ्च आकरो महान्। तथा रामः वर्तते, ऐश्वर्यरसं सम्यक् जानाति, कथम् ऐश्वर्यस्य अनुभवः कर्तुमिति सः जानाति, रसज्ञः वर्तते, रसिकः वर्तते, कामानाम् आकरः वर्तते, तथापि सः त्यागं कृतवान् इति। एतादृश त्यागभावना भगवतः रामस्य अनितरसाधारणः। तं त्यागभावनाम् एव प्रदर्शयितुं कथासु विभिन्नाः विधाः परिकल्प्य कवयः इमं त्यागं तावत् सर्वेपि कवयः तत्र रामस्य चरित्रे अनेकथा तद् जैनरामायणं वर्तते, बौद्धरामायणं वर्तते, सर्वं वर्तते, परन्तु सर्वैरपि रामायणकर्तृभिः रामस्य अयं त्यागाख्यः गुणः न विस्मृतः, सर्वैः प्रधानतया सः गुणः निरूपितः इति। भवान् न्यायशास्त्रविज्ञः अथ वेदान्तशास्त्र तत्र विज्ञः अपि, परन्तु साहित्यमपि तथैव नाम भवान् जानाति, साहित्ये नाम बहूनि काव्यानि अपि भवता रचितानि, कानि काव्यानि तानि कृपया। एवं तत्र संस्कृतभारती नुतिः इति एकम्, अनन्तरं जानकीशतकम् इति एकं, श्रीवेङ्कटेश्वरस्तवः इति अत्र विराजमानस्य भगवतः स्तुतिरूपम् एकं काव्यम्, एवं प्रायः स्तुतिरूपमेव काव्यं विरचितं वर्तते। जानकीशतकम् इत्यस्य वैशिष्ट्यं कृपया सश्लोकं दर्शकेभ्यः पुरस्कुर्यात् भवान्। एवम् एकं श्लोकम् अहं वदामि। पदसरसिजगन्धं नेत्रराजीवकान्तिं मुखजलरुहतेजो नाभिपद्मावकाशम् अनुभवितुमसौ त्वां पद्मिनीं गाहमानः परमपुरुषहं सः मृग्यतां मानसे गात् इति श्लोकः। अत्र किं वर्ण्यते, परमपुरुषाख्यः हंसः सः मानसे, योगिनां मानसे मृग्यताम् अगात्। मानसे इदानीं नास्ति सः, हंसः मानससरोवरे एव मृग्यः भवति तिष्ठति, तत्र लभ्यते, तत्रापि मृग्यः जातः, तत्र न लभ्यते इति एवं परमपुरुषहंसः मानसे मृग्यताम् अगात्। परमपुरुषः अत्र रामः, सः कुत्र गतः, सः त्वां पद्मिनीम् अनुभवितुं, त्वां जानकीं पद्मिनीम् अनुभवितुं त्वां गाहमानः, तत्रैव सः मग्नः, मानसे इदानीं नास्ति, योगिनां मानसे इदानीं दुर्लभः जातः। तत्र पद्मिनी कथं, जानकी पद्मिनी कथं, पद्मिनी नाम पद्मसरोवरः, पुष्करिणी, जानक्याः पद्मिनीत्वं कथं, एवं श्लेषः नाम रूपकं वर्तते। एवं तत्र पद्मानि विकसितानि सन्ति जानक्याख्यायां पद्मिन्यां। तत्र पदकमलसुगन्धम् इत्युक्तं, पदकमलं वर्तते, नेत्रकमलं वर्तते, मुखकमलं वर्तते, नाभिकमलं वर्तते इति अनेकानि कमलानि विकसितानि सन्ति इति कृत्वा सा पद्मिनी, जानकी स्वयमेव पद्मिनी वर्तते। तथा अयं हंसः किमर्थं तत्र गच्छति, पदकमलसुगन्धम्
अनुभवित अनन्तरं पद्मिनी इति कामशास्त्रे उत्तमा स्त्री इति उच्यते, हंसः इति उत्तमः पुरुषः उच्यते, अतः हंसस्य पद्मिन्या सह एव योगः उचितः इति कृत्वा पद्मिनीं हंसः अवगाहते इत्यपि। बहु सम्यक्। तत्र विविधशास्त्राणां वस्तुतः सन्निवेशः कृतः। एवं साधारणतः नाम ज्ञातुं न शक्यते। प्रतीयते स्म यत् एवं साधारणः कश्चन श्लोकः, परन्तु भवदीया या तत्र विज्ञता अस्ति शास्त्राणां सा अत्र परिलक्षिता जाता। अहं पुनरपि दर्शकपक्षतः अथवा अस्मत्पक्षतः अत्र भवते विशिष्य धन्यवादान् समर्पयामि, नमश्च करोमि। अस्मत् सौभाग्यफलम् अनुभवामि, धन्यवादाः। शास्त्राधृतं श्लोका